किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहिजं भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहिजं भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहिजं भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहिजं भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहिजं भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहिजं भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं
परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसिजहि जम्भारिमुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते किरीटं वैरीचं परिहरपुरः कैटभपिदः
कठोरे कोटीरे स्खलसि जहि जम्भारि मुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसि जहि जम्भारि मुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसि जहि जम्भारि मुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते। किरीटं वैरीचं परिहरपुरः कैटभपिदः कठोरे कोटीरे स्खलसि जहि जम्भारि मुकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयान्तस्य भवनम् भवस्याम् अभ्युत्थानम् तव परिजनोक्तिर्विजयते।